ॐ यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च आयुः कीर्तिं प्रजां ददुः भागदेयेनैवैनं प्रणयति ब्राह्मणपौरुषेय उद्धरेतु ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतिर्वै देवतास्ता सर्वा वेदविधि ब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्नाश्लीलं कीर्तये देता एव देवताः प्रीणाति ओं शतमानं भवति यदायुः पुरुषस्यतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः श्री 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 सहस्रलिंगेश्वर स्वामी संपूर्णानुग्रह कृपाकटाक्षा फलसिद्धिरस्तु तथास्तु सकल सन्मंगलानि भवन्तु तथास्तु उद्योग व्यापार रंगेन दिन दिनाभिवृद्धिरस्तु तथास्तु दीर्घायुष्मान् भव वंशाभिवृद्धिरस्तु गोत्राभिवृद्धिरस्तु दिन दिनाभिवृद्धिरस्तु तथास्तु।